मा कश्चित् दुःखभाग् भवेत्। अत्रोपस्थितेभ्यः सर्वेभ्यः नमो नमः। संस्कृतदिने संस्कृतसप्ताहे च सर्वेभ्यः शुभकामनाः। अहम् आयुषी काण्डपालः दशमकक्षायाः छात्रा अस्मि। अद्य अहं संस्कृतभाषायां संस्कृतदिने च भाषणं ददामि। अहं भाषणं श्लोकेन सह आरम्भं करिष्यामि। सरलभाषा संस्कृतं, सरसभाषा संस्कृतं, सरलसरसमनोज्ञमङ्गलदेवभाषा संस्कृतं। संस्कृतस्य विषये किं वक्तव्यम्, एतावत् कथनीयमस्ति। संस्कृतदिवसः प्रतिवर्षं श्रावणमासस्य पूर्णिमायाः दिने भवति। तस्मिन् एव दिने भ्रातृभगिनी सौहार्दोत्सव रक्षाबन्धनम् अपि भवति। विश्वस्य सर्वासु भाषासु संस्कृतभाषा प्रमुखा, सुरीला, सरलतमा च भाषा अस्ति। संस्कृतभाषायाः इतिहासः अतीव पुरातनः अस्ति। तथ्यतर्काणाम् आधारेण संस्कृतभाषा प्राचीनतमा भाषा इति मन्यते। न केवलं भारतस्य अपितु सम्पूर्णस्य विश्वस्य संस्कृतभाषा प्राचीनतमा भाषा अस्ति। संस्कृतम् ईश्वरस्य भाषा अपि मन्यते। अनेकानां भाषाणां जननी अपि अस्ति। अस्माकं भारतीयसंस्कृतेः आधारः संस्कृतम् अस्ति। संस्कृतं यथा लिख्यते तथा पठ्यते, तत् इति कारणतः वैज्ञानिकतम भाषा अस्ति। अस्माकं भारतीयसंस्कृतिः मूल्यानि केवलं संस्कृततः एव। अस्माकं भारतीय अध्यात्मस्य आधारः संस्कृतमस्ति। परन्तु अद्यत्वे वयं भारतीयाः हिन्दी, संस्कृत आदीनां भाषाः एतादृशं स्तरं नीतवन्तः यत् तेषां प्रचारस्य आवश्यकता वर्तते। नूतने शिक्षाव्यवस्थाम् अपि संस्कृतिः विकल्परूपेण स्थापिता अस्ति, यदा तु अनिवार्यं कर्तुम् अतीव महत्त्वपूर्णम् अस्ति। अद्य संस्कृतभाषा केवलं मन्त्रपाठभाषारूपेण न्यूनीकृतवन्तः। अतीव लज्जाजनकः यत् वयं भारतीयाः अस्माकं स्वभाषायाः संस्कृतस्य महत्त्वं न दत्तवन्तः। अद्यत्वे वयं भारतीयाः अस्माकं स्वसन्ततिभ्यः आङ्ग्ल, फ्रेञ्च् आदीनां भाषाणां शिक्षणं कृत्वा गौरवम् अनुभवामः। हिन्दी, संस्कृत च वक्तुं लज्जाम् अनुभवामः। यदि वयं भारतीयाः स्वभाषायाः आदरं न कुर्मः तर्हि जगतः किम् अपेक्षितुं शक्नुमः? यदि वयं भारतीयाः अस्माकं स्वभारतीयसंस्कृतेः रक्षणं कर्तुम् इच्छामः तर्हि हिन्दी, संस्कृत आदीनां भाषाः गौरवेण स्वीक्रियमाणाः भवेयुः। अंत में मैं यह कहना चाहती हूँ कि संस्कृत, जो कि हमारी प्राचीनतम भाषा है, हमारी देव भाषा है और प्राचीन आर्यावर्त में हमारी मातृभाषा भी हुआ करती थी, वह भाषा आज इस स्तर पर आ चुकी है कि उसके प्रचार प्रसार की आवश्यकता पड़ रही है। हम अपनी स्वयं की भाषा को भूल जा रहे हैं। हमें यह लगता है कि अगर हम अंग्रेजी बोलेंगे, अगर हम पाश्चात्य की संस्कृति का अनुसरण करेंगे तब हम शिक्षित हैं। क्या जो संस्कृत के विद्वान जन हैं, जो संस्कृत का उपयोग करते हैं, क्या वह अशिक्षित है? नहीं, यह सिर्फ हमारी मानसिकता है जो कि इस भाषा को निम्नतम स्तर पर ला चुकी है। हमें सिर्फ संस्कृत का प्रचार प्रसार नहीं करना है, परंतु उसको स्वयं बोलने का प्रयास करना है। संस्कृत हमें हमारी भारतीय संस्कृति से जोड़ती है और भारतीय संस्कृति हमें हमारे प्राचीन इतिहास, आर्यावर्त के प्राचीन इतिहास के बारे में बताती है। संस्कृत जैसी अद्भुत भाषा पूरे विश्व में कोई नहीं है, क्योंकि एक वाक्य में शब्दों को अगर हम अलट पलट भी दें तब भी उसका अर्थ नहीं बदलता। संस्कृतम विना तो जीवनम न अस्ति, संस्कृत के बिना जीवन नहीं है। अंत में मैं अपने वाणी को विराम देते हुए यही कहूंगी कि सिर्फ प्रचार प्रसार मत करिए संस्कृत का, परंतु स्वयं बोलने का प्रयास करिए। अंग्रेजी या पाश्चात्य की संस्कृति का अनुसरण करने से कुछ नहीं होता। जयतु संस्कृतम, जयतु भारतम। धन्यवाद।